ओम ह्रां ह्रीं ह्रौं सः सूर्याय नमः। आज आप दिव्य सूर्य अष्टोत्तर शतनाम स्तोत्र श्रवण करने वाले हैं। भगवान सूर्य ग्रहों के राजा माने जाते हैं और भगवान सूर्य की कृपा जिसके ऊपर होती है उसकी समस्त प्रकार की ग्रह बाधाएं शांत हो जाती हैं, क्योंकि जब राजा की कृपा हो जाए तो निश्चित ही है कि प्रजा की और सेनापतियों की कृपा तो अपने आप ही मिलने लगती है। भगवान सूर्य का यह स्तोत्र जो व्यक्ति पाठन करता है या श्रवण करता है उसके जीवन से समस्त प्रकार के दोष मिट जाते हैं, नकारात्मक ऊर्जाओं का नाश होता है, दरिद्रता दूर होती है और ग्रह बाधा शांत होती ही होती है। समस्त प्रकार की रोग व्याधि भी शांत हो जाती है। भगवान सूर्य का यह स्तोत्र नित्य प्रतिदिन सुबह सुबह हमें श्रवण करने का या पाठन करने का प्रयास करना चाहिए। जब इस स्तोत्र को हम लगातार पाठन करने लगते हैं, श्रवण करने लगते हैं, शरीर पर एक अनोखा तेज प्रकट होता है जिससे मान और सम्मान की भी प्राप्ति होती है। चलिए श्रवण करते हैं भगवान सूर्य का अष्टोत्तर शतनाम स्तोत्र और भगवान सूर्य की कृपा प्राप्त करते हैं। ओमथ सूरस्याष्टोत्तर शतनाम स्तोत्रम् जन्मेजय उवाच कथं कुरुणां वृषभः सतुराजा युधिष्ठिरः विप्रार्थमाराधितवान् सूर्यमदभुतदर्शनं वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र सम्प्रवक्ष्याम्यशेषतः धौम्येन तु यथा पूर्वे पार्थाय सुमहात्मने नामष्टशतमाख्यातं तच्छृणुष्व महामते। धौम्य उवाच सूर्योर्यमा भगस्त्वष्ट उषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्च तेजश्च खम्बायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारश्च एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शैरीशनिश्चरः ब्रह्मा विष्णुरुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिसर्वमलाश्रयः कलाकाष्ठमुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्त सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो सुश्च जीमूतो जीवनोरिह भूतास्त्रयो भूतपतिः सर्वलोक नमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिर्लालुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरी धूमकेतु रादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः प्रजाद्वारं सर्गद्वारं मोक्षद्वारं त्रिविष्टरं दाह्यकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः फलश्रुति एतत् वै कीर्तनीयश्च सूरस्यामित तेजसः नामाष्टशतकं वेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयक्षसेवितं असुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्राणिपतितोषिहिताय भास्करं सूर्योदये यः सुसमाहितः पठेत सपुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेक्षुषि सुमनाः समाहित
समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत कामान् मानसायथेप्सितम्। ॐ श्रीमहाभारते वनपर्वणि धौम्ययुधिष्ठिरसंवादे सूरस्याष्टोत्तरशतनामं स्तोत्रम् सम्पूर्णम्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। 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 अथ सूरस्याष्टोत्तरशतनामि स्तोत्रम्। जन्मेजय उवाच कथं कुरुणां वृषभः स तु राजा युधिष्ठिरः विप्रार्थमाराधितवान् सूर्यमदभुतदर्शनं। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र सम्प्रवक्ष्याम्यशेषतः। धौम्येन तु यथा पूर्वे पार्थाय सुमहात्मने नामष्टशतमाख्यातं तच्छृणुष्व महामते। धौम्य उवाच सूर्योर्यमा भगत्वष्ट उषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्या पश्च तेजश्च खम्बायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारश्च एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शैरीशनेश्चरः। ब्रह्मा विष्णुरुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जठरश्चाग्निरैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिसर्वमलाश्रयः कलाकाष्ठमुहूर्ताश्च क्षपायामस्तथा क्षणः। संवत्सरकरो स्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तसनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसुश्च जीमूतो जीवनोरिह। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिर्लालुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरी धूमकेतु रादिदेवोदितेः सुतः। द्वादशात्मा रविन्दाक्षः पिता माता पितामहः प्रजाद्वारं सर्गद्वारं मोक्षद्वारं त्रिविष्टरं। दाह्यकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। फलश्रुति एतत् वै कीर्तनीयश्च सूरस्यामित तेजसः नामाष्टशतकं वेदं प्रोक्तमेतत् स्वयंभुवा। सुरगणपितृयक्षसेवितं असुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्राणिपतितोषिहिताय भास्करं। सूर्योदये यः सुसमाहितः पठेत सपुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा। धृतिं च मेधां च स विन्दते पुमान्। इमं स्तवं देववरस्य यो नरः प्रकीर्तयेक्षुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत कामान् मानसायथेप्सितम्। ॐ श्रीमहाभारते वनपर्वणि धौम्ययुधिष्ठिरसंवादे सूरस्याष्टोत्तरशतनामं स्तोत्रम् सम्पूर्णम्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। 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 ॐ ह्रां ह्रीं ह्रौं सः
सूर्याय नमः। ओमथ सूरस्याष्टोत्तरशतनामि स्तोत्रम्। जन्मेजय उवाच कथं कुरुणां वृषभः स तु राजा युधिष्ठिरः विप्रार्थमाराधितवान् सूर्यमदभुतदर्शनं। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र सम्प्रवक्ष्याम्यशेषतः। धौम्येन तु यथा पूर्वे पार्थाय सुमहात्मने नामष्टशतमाख्यातं तच्छृणुष्व महामते। धौम्य उवाच सूर्योर्यमा भगस्त्वष्ट उषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्या पश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारश्च एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शैरीशनिश्चरः ब्रह्मा विष्णुरुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिसर्वमलाश्रयः कलाकाष्ठमुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्त सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो सुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिर्लालुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरी धूमकेतु रादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः प्रजाद्वारं सर्गद्वारं मोक्षद्वारं त्रिविष्टरं दाह्यकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः फलश्रुति एतत् वै कीर्तनीयश्च सूरस्यामित तेजसः नामाष्टशतकं वेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपित्रयक्षसेवितं असुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्राणिपतितोषिहिताय भास्करं सूर्योदये यः सुसमाहितः पठेत सपुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेक्षुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत कामान् मानसायथेप्सितम्। ॐ श्रीमहाभारते वनपर्वणि धौम्ययुधिष्ठिरसंवादे सूरस्याष्टोत्तरशतनामं स्तोत्रं सम्पूर्णम्। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। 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 ओमथ सूरस्याष्टोत्तरशतनामि स्तोत्रम्। जन्मेजय उवाच कथं कुरुणां वृषभः स तु राजा युधिष्ठिरः विप्रार्थमाराधितवान् सूर्यमदभुतदर्शनं। वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र सम्प्रवक्ष्याम्यशेषतः। धौम्येन तु यथा पूर्वे पार्थ
पार्थाय सुमहात्मने नामष्टशतमाख्यातं दक्षिणुस्व महामते धौम्य उवाच सूर्योर्यमा भगत्वष्ट उसार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्च तेजश्च खम्बायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारश्च एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शैरीशनिश्चरः ब्रह्मा विष्णुरुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिसर्वमलाश्रयः कलाकाष्ठमुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तसनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो सुश्च जीमूतो जीवनोरिह भूतास्त्रयो भूतपतिः सर्वलोक नमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिर्लालुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरी धूमकेतु रादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः प्रजाद्वारं सर्गद्वारं मोक्षद्वारं त्रिविष्टरं दाह्यकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः फलश्रुति एतत् वै कीर्तनीयश्च सूरस्यामित तेजसः नामाष्टशतकं वेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपित्रयक्षसेवितं असुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्राणिपतितोषिहिताय भास्करं सूर्योदये यः सुसमाहितः पठेत सपुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेक्षुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत कामान् मानसायथेप्सितम् ॐ श्रीमहाभारते वनपर्वणि धौम्ययुधिष्ठिरसंवादे सूरस्याष्टोत्तरशतनामं स्तोत्रं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः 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 मथ सूरस्याष्टोत्तरशतनामि स्तोत्रं जन्मेजय उवाच कथं कुरुणां वृषभः स तु राजा युधिष्ठिरः विप्रार्थमाराधितवान् सूर्यमदभुतदर्शनं वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र सम्प्रवक्ष्याम्यशेषतः धौम्येन तु यथा पूर्वे पार्थाय सुमहात्मने नामष्टशतमाख्यातं दक्षिणुस्व महामते धौम्य उवाच सूर्योर्यमा भगत्वष्ट उसार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्च तेजश्च खम्बायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारश्च एव च इन्द्रो विवस्वान् दीप्ता
दीप्तांशुः शुचिः शैरीशनेश्चरः ब्रह्मा विष्णुरुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिसर्वमलाश्रयः कलाकाष्ठमुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्त सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो सुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिर्लालुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरी धूमकेतु रादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः प्रजाद्वारं सर्गद्वारं मोक्षद्वारं त्रिविष्टरं दाह्यकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः फलश्रुति एतत् वै कीर्तनीयश्च सूरस्यामित तेजसः नामाष्टशतकं वेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयक्षसेवितं असुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्राणिपतितोषिहिताय भास्करं सूर्योदये यः सुसमाहितः पठेत सपुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेक्षुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत कामान् मानसायथेप्सितम् ॐ श्रीमहाभारते वनपर्वणि धौम्युधिष्ठिरसंवादे सूरस्याष्टोत्तरशतनामं स्तोत्रं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः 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 मथ सूरस्याष्टोत्तरशतनामि स्तोत्रं जन्मेजयुवाच कथं कुरुणां वृषभः स तु राजा युधिष्ठिरः विप्रार्थमाराधितवान् सूर्यमदभुतदर्शनं वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र सम्प्रवक्ष्याम्यशेषतः धौम्येन तु यथा पूर्वे पार्थाय सुमहात्मने नामष्टशतमाख्यातं तच्छृणुष्व महामते धौम्य उवाच सूर्योर्यमा भगस्त्वष्ट ऊषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्च तेजश्च खम्बायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारश्च एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शैरीशनेश्चरः ब्रह्मा विष्णुरुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिसर्वमलाश्रयः
मलाश्रयः कलाकाष्ठमुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थ कालचक्रो विभावसु पुरुषः शाश्वतो योगी व्यक्ताव्यक्त सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो सुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिर्लालुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरी धूमकेतु रादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः प्रजाद्वारं सर्गद्वारं मोक्षद्वारं त्रिविष्टरं दाह्यकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः फलश्रुति एतत् वै कीर्तनीयश्च सूरस्यामित तेजसः नामाष्टशतकं वेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपितृयक्षसेवितं असुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्राणिपतितोषिहिताय भास्करं सूर्योदये यः सुसमाहितः पठेत सपुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेक्षुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत कामान् मानसायथेप्सितम् ॐ श्रीमहाभारते वनपर्वणि धौम्ययुधिष्ठिरसंवादे सूरस्याष्टोत्तरशतनामं स्तोत्रं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः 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 मथ सूरस्याष्टोत्तरशतनामि स्तोत्रं जन्मेजय उवाच कथं कुरुणां वृषभः स तु राजा युधिष्ठिरः विप्रार्थमाराधितवान् सूर्यमदभुतदर्शनं वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र सम्प्रवक्ष्याम्यशेषतः धौम्येन तु यथा पूर्वे पार्थाय सुमहात्मने नामष्टशतमाख्यातं तच्छृणुष्व महामते धौम्य उवाच सूर्योर्यमा भगस्त्वष्ट उषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्च तेजश्च खम्बायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारश्च एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शैरीशनिश्चरः ब्रह्मा विष्णुरुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिसर्वमलाश्रयः कलाकाष्ठमुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थ कालचक्रो विभावसु पुरुषः शाश्वतो योगी व्यक्ताव्यक्त सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो सुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिर्लालुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो
विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरी धूमकेतु रादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः प्रजाद्वारं सर्गद्वारं मोक्षद्वारं त्रिविष्टरं दाह्यकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः फलश्रुति एतत् वै कीर्तनीयश्च सूरस्यामित तेजसः नामाष्टशतकं वेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपित्रयक्षसेवितं असुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्राणिपतितोषिहिताय भास्करं सूर्योदये यः सुसमाहितः पठेत सपुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेक्षुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत कामान् मानसायथेप्सितम् ॐ श्रीमहाभारते वनपर्वणि धौम्युधिष्ठिरसंवादे सूरस्याष्टोत्तरशतनामं स्तोत्रं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः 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 मथ सूरस्याष्टोत्तरशतनामि स्तोत्रं जन्मेजय उवाच कथं कुरुणां वृषभः स तु राजा युधिष्ठिरः विप्रार्थमाराधितवान् सूर्यमदभुतदर्शनं वैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र सम्प्रवक्ष्याम्यशेषतः धौम्येन तु यथा पूर्वे पार्थाय सुमहात्मने नामष्टशतमाख्यातं दक्षिणुस्व महामते धौम्य उवाच सूर्योर्यमा भगत्वष्ट ऊषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्च तेजश्च खम्बायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारश्च एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शैरी शनिश्चरः ब्रह्मा विष्णुरुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिसर्वमलाश्रयः कलाकाष्ठमुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थ कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्त सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो सुश्च जीमूतो जीवनोरिह भूतास्त्रयो भूतपतिः सर्वलोक नमस्कृतः सृष्टा संवर्तको वह्निः सर्वस्यादिर्लालुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरी धूमकेतु रादिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः प्रजाद्वारं सर्गद्वारं मोक्षद्वारं त्रिविष्टरं दाह्यकर्ता प्रशान्तात्मा विश्वात्मा विश्वतो मुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः फलश्रुति एतत् वै कीर्तनीयश्च
यस्य सूरस्यामित तेजसः नामाष्टशतकं वेदं प्रोक्तमेतत् स्वयंभुवा सुरगणपित्रयक्षसेवितं असुरनिशाचरसिद्धवन्दितं वरकनकहुतासनप्रभं प्राणिपतितोषिहिताय भास्करं सूर्योदये यः सुसामाहितः पठेत सपुत्रदारान् धनरत्नसञ्चयान् लभेत जातिस्मरतां नरः सदा धृतिं च मेधां च स विन्दते पुमान् इमं स्तवं देववरस्य यो नरः प्रकीर्तयेक्षुषि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागरात् लभेत कामान् मानसायथेप्सितम् ॐ श्रीमहाभारते वनपर्वणि धौम्ययुधिष्ठिरसंवादे सूरस्याष्टोत्तरशतनामं स्तोत्रं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः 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 ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः।